सुब्रह्मण्य पञ्चदशाक्षरी मन्त्रः। ॐ अस्य श्री सुब्रह्मण्य पञ्चदशाक्षरी महामन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः श्री सुब्रह्मण्यो देवता। ॐ श्रीं ह्रीं क्लीं इति बीजं शरवणभव इति शक्तिः। ऐं ईं नं लं सौः इति कीलकं श्री सुब्रह्मण्य प्रसाद सिद्ध्यर्थे जपे विनियोगः। ध्यानम् सिन्दूरारुणमिन्दुपद्मजीभिः षड्भिर्मुखैर्भासितं कारुण्यामृतपूरसुन्दरगरैः मान्तं द्विषल्लोचनैः बिभ्राणं वरमब्जयुग्ममभयं शक्तिद्वयं कार्मुकम् खड्गं चर्मपृषत्कमङ्कुशगदे वल्ली समीक्षे हृदि। मूलमन्त्रः ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव। ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव। ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव। ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव। ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव। ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव। ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव। ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव। ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव। ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव। ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव। ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव। श्री अन्नपूर्णा मन्त्रः। ॐ श्री सुब्रह्मण्य पञ्चदशाक्षरी मन्त्रः। ॐ
अस्य श्री सुब्रह्मण्य पंचदशाक्षरी महामन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः श्री सुब्रह्मण्यो देवता ॐ श्रीं ह्रीं क्लीं इति बीजं शरवणभव इति शक्तिः ऐं ईं नं लं सौः इति कीलकम् श्री सुब्रह्मण्य प्रसाद सिद्ध्यर्थे जपे विनियोगः ध्यानम् सिन्दूरारुणमिन्दु पद्मजीभिः षड्भिर्मुखैर्भासितम् कारुण्यामृतपूरसुन्दरगणैः मान्तं द्विषल्लोचनैः बिभ्राणं वरमब्जयुग्ममभयं शक्तिद्वयं कार्मुकम् खड्गं चर्मपृषद्गमङ्कुशगदे वल्लीसमीक्षे हृदि मूलमन्त्रः ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव श्री अन्नपूर्णा मन्त्रः ॐ श्री सुब्रह्मण्य पंचदशाक्षरी मन्त्रः ॐ अस्य श्री सुब्रह्मण्य पंचदशाक्षरी महामन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः श्री सुब्रह्मण्यो देवता
ॐ श्रीं ह्रीं क्लीं इति बीजं शरवणभव इति शक्तिः ऐं ईं नं लं सौः इति कीलकम् श्रीसुब्रह्मण्यप्रसादसिद्ध्यर्थे जपे विनियोगः ध्यानम् सिन्दूरारुणमिन्दुपद्मजीभिः षड्भिर्मुखैर्भासितम् कारुण्यामृतपूरसुन्दरकरैः भान्तम् द्विषल्लोचनैः बिभ्राणम् परमब्जयुग्ममभयम् शक्तिद्वयम् कार्मुकम् खड्गम् चर्मपृषत्कमङ्कुशगदे वल्लीसमीक्षे हृदि मूलमन्त्रः ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव श्री अन्नपूर्णा मन्त्रः ॐ श्री सुब्रह्मण्य पञ्चदशाक्षरी मन्त्रः ॐ अस्य श्री सुब्रह्मण्य पञ्चदशाक्षरी महामन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः श्री सुब्रह्मण्यो देवता ॐ श्रीं ह्रीं क्लीं इति बीजं शरवणभव इति शक्तिः ऐं ईं नं
लं सौः इति कीलकम् श्रीसुब्रह्मण्यः प्रसादसिद्ध्यर्थे जपे विनियोगः ध्यानम् सिन्दूरारुणमिन्दुपद्मदीभिः षड्भिर्मुखैर्भासितम् कारुण्यामृतपूरसुन्दरकरैः बान्तम् द्विषल्लोचनैः बिभ्राणम् परमब्जयुग्ममभयम् शक्तिद्वयम् कार्मुकम् खड्गम् चर्मपृषत्कमङ्कुशगदे वल्लीसमीक्षे हृदि मूलमन्त्रः ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव ॐ श्रीं ह्रीं क्लीं ऐं ईं नं लं सौः शरवणभव श्री अन्नपूर्णा मन्त्रः